नमो अस्तमीलग्रेवाय सहस्राक्षाय पीयूषे अतो ये अश्वसत्त्वा ओतेभ्योऽकरं नमः प्रमुञ्चधन्वनस्तपुटयोराप्तियोच्चान् याष्टमे हस्तयवत्पराधो भगवोऽवत अवतत्पदनस्त्वगं सहस्राक्षशतेषुषे निषेद्य शल्याधां मुको शिवो नः सुपदाभव विद्धङ्गनपतिना विशल्य भाडभागं मुत अनेहं नस्येषवः पुवत्सनि सङ्गते एतस्मे रक्तमहत्ते भवोपते विनः तयास्मान् विश्वतस्मयित्मयावरिक्कुश नमस्ते अस्वायुधाचानातकाय कृष्णवे उभाभ्यामुपतेन बाहुभ्यां तव वन्दने परिते धन्वनायेति रस्तां दृढग्विश्वतः अतो यैषु विश्वभारे अस्मिन् निदेहितम् शम्भवे नमः नमस्ते अश्वभगवन् विश्वेश्वरायतः देवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवायस्ते वन्दः देवाय नमः नमो हिरण्यवाहवे सेनाम्न्यदिशां च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः कपिञ्जराय विषीमदेवधीनां पतये नमो नमो बभ्रुषाय इत्यादिने नानां पतये नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवत्येत्यै जगतां पतये नमो नमो रुद्राय तथा विघे क्षेत्राणां पतये नमो